ॐ नमः शिवाय। शिव पार्वती स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुवेन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जय विग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्च सृष्टि स्थिति संहृताभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां अतिसुन्दराभ्यां अत्यन्तमासक्तहृदम्बुजाभ्यां अशेषलोकैकहितङ्कराभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कंकालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां अशुभापहाभ्यां अशेषलौकैकविशेषिताभ्यां अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रवीन्द्रवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामभृद्भ्यां सोमावती शान्तवतीश्वराभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शंकर पार्वतीभ्यां।
नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विश्वेन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जय विग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्च सृष्टि स्थिति संहृताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां अतिसुन्दराभ्यां अत्यन्तमासक्तहृदम्बुजाभ्यां अशेषलोकैकहितङ्कराभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कंकालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां अशुभापाभ्यां अशेषलौकैकविशेषिताभ्यां अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्द्रवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामभृद्भ्यां सोमावती शान्तवतीश्वराभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विश्वेन्द्रसुपूजिताभ्यां
विभूतिपाटीरविलेपनाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् जगदीश्वराभ्याम् जगत्पतिभ्याम् जय विग्रहाभ्याम् जम्भारिमुख्यैरभिवन्दिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् परमौषधाभ्याम् पञ्चाक्षरी पञ्जररञ्जिताभ्याम् प्रपञ्च सृष्टि स्थिति संहिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् कलिनाशनाभ्याम् कङ्कालकल्याणवपुर्धराभ्याम् कैलासशैलस्थितदेवताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् अशुभापाभ्याम् अशेषलौकैकविशेषिताभ्याम् अकुण्ठिताभ्याम् स्मृतिसंभृताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् रथवाहनाभ्याम् रवीन्द्रवैश्वानरलोचनाभ्याम् राकाशशाङ्काभमुखाम्बुजाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् जटिलन्धराभ्याम् जरामृतिभ्याम् च विवर्जिताभ्याम् जनार्दनाब्जोद्भवपूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् विषमेक्षणाभ्याम् बिल्वच्छदामल्लिकदामभृद्भ्याम् सोमावती शान्तवतीश्वराभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् पशुपालकाभ्याम् जगत्त्रयीरक्षणबद्धहृद्भ्याम् समस्तदेवासुरपूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् नवयौवनाभ्याम् परस्पराश्लिष्टवपुर्धराभ्याम् नगेन्द्रकन्या वृषकेतनाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् सरसोत्सवाभ्याम् नमस्कृताभीष्टवरप्रदाभ्याम् नारायणेनार्चितपादुकाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् वृषवाहनाभ्याम् विरिञ्चि विश्वेन्द्रसुपूजिताभ्याम् विभूतिपाटीरविलेपनाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् जगदीश्वराभ्याम् जगत्पतिभ्याम् जय विग्रहाभ्याम् जम्भारिमुख्यैरभिवन्दिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम्
नमः शिवाभ्याम् परमौषधाभ्याम् पञ्चाक्षरी पञ्जररञ्जिताभ्याम् प्रपञ्च सृष्टि स्थिति संहिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् कलिनाशनाभ्याम् कङ्कालकल्याणवपुर्धराभ्याम् कैलासशैलस्थितदेवताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् अशुभापाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्याम् स्मृतिसंभृताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् रथवाहनाभ्याम् रवीन्द्रवैश्वानरलोचनाभ्याम् राकाशशाङ्काभमुखाम्बुजाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् जटिलन्धराभ्याम् जरामृतिभ्याम् च विवर्जिताभ्याम् जनार्दनाब्जोद्भवपूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् विषमेक्षणाभ्याम् बिल्वच्छदामल्लिकदामभृद्भ्याम् सोमावती शान्तवतीश्वराभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् पशुपालकाभ्याम् जगत्त्रयीरक्षणबद्धहृद्भ्याम् समस्तदेवासुरपूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् नवयौवनाभ्याम् परस्पराश्लिष्टवपुर्धराभ्याम् नगेन्द्रकन्या वृषकेतनाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् सरसोत्सवाभ्याम् नमस्कृताभीष्टवरप्रदाभ्याम् नारायणेनार्चितपादुकाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् वृषवाहनाभ्याम् विरिञ्चि विश्वेन्द्रसुपूजिताभ्याम् विभूतिपाटीरविरेपनाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् जगदीश्वराभ्याम् जगत्पतिभ्याम् जय विग्रहाभ्याम् जम्भारिमुख्यैरभिवन्दिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् परमौषधाभ्याम् पञ्चाक्षरी पञ्जररञ्जिताभ्याम् प्रपञ्च सृष्टि स्थिति संहिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम्
अशेषलोकैकहितङ्कराभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् कलिनाशनाभ्याम् कंकाल कल्याण वपुर्धराभ्याम् कैलास शैल स्थित देवताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् अशुभापाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्याम् स्मृतिसम्भृताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् रथवाहनाभ्याम् रवीन्द्रवैश्वानरलोचनाभ्याम् राकाशशाङ्काभमुखाम्बुजाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् जटिलन्धराभ्याम् जरामृतिभ्याम् च विवर्जिताभ्याम् जनार्दनाब्जोद्भवपूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् विषमेक्षणाभ्याम् बिल्वच्छदामल्लिकदामभृद्भ्याम् सोमावती शान्तवतीश्वराभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् पशुपालकाभ्याम् जगत्त्रयीरक्षणबद्धहृद्भ्याम् समस्त देवासुरपूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् नवयौवनाभ्याम् परस्पराश्लिष्टवपुर्धराभ्याम् नगेन्द्रकन्या वृषकेतनाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् सरसोत्सवाभ्याम् नमस्कृताभीष्टवरप्रदाभ्याम् नारायणेनार्चितपादुकाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् वृषवाहनाभ्याम् विरिञ्चि विष्णुवेन्द्रसुपूजिताभ्याम् विभूतिपाटीरविरेपनाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् जगदीश्वराभ्याम् जगत्पतिभ्याम् जय विग्रहाभ्याम् जम्भारिमुख्यैरभिवन्दिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् परमौषधाभ्याम् पञ्चाक्षरी पञ्जररञ्जिताभ्याम् प्रपञ्च सृष्टि स्थिति संहृताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् कलिनाशनाभ्याम् कंकाल कल्याण वपुर्धराभ्याम् कैलास शैल स्थित देवताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम्
नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलौकैकविशेषिताभ्याम् अकुण्ठिताभ्याम् स्मृतिसम्भृताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् रथवाहनाभ्याम् रवीन्द्रवैश्वानरलोचनाभ्याम् राकाशशाङ्काभमुखाम्बुजाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् जटिलन्धराभ्याम् जरामृतिभ्याम् च विवर्जिताभ्याम् जनार्दनाब्जोद्भवपूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् विषमेक्षणाभ्याम् बिल्वच्छदामल्लिकदामभृद्भ्याम् सोमावती शान्तवतीश्वराभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् पशुपालकाभ्याम् जगत्त्रयीरक्षणबद्धहृद्भ्याम् समस्तदेवासुरपूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् नवयौवनाभ्याम् परस्पराश्लिष्टवपुर्धराभ्याम् नगेन्द्रकन्या वृषकेतनाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् सरसोत्सवाभ्याम् नमस्कृताभीष्टवरप्रदाभ्याम् नारायणेनार्चितपादुकाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् वृषवाहनाभ्याम् विरिञ्चि विष्णुवेन्द्रसुपूजिताभ्याम् विभूतिपाटीरविरेपनाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् जगदीश्वराभ्याम् जगत्पतिभ्याम् जय विग्रहाभ्याम् जम्भारिमुख्यैरभिवन्दिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् परमौषधाभ्याम् पञ्चाक्षरी पञ्जररञ्जिताभ्याम् प्रपञ्च सृष्टिस्थितिसंहृताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् कलिनाशनाभ्याम् कङ्कालकल्याणवपुर्धराभ्याम् कैलासशैलस्थितदेवताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलौकैकविशेषिताभ्याम् अकुण्ठिताभ्याम् स्मृतिसम्भृताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् रथवाहनाभ्याम् रवीन्द्रवैश्वानरलोचनाभ्याम्
राकाशशाङ्काभमुखाम्बुजाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् जटिलन्धराभ्याम् जरामृतिभ्याम् च विवर्जिताभ्याम् जनार्दनाब्जोद्भवपूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् विषमेक्षणाभ्याम् बिल्वच्छदामल्लिकदामभृद्भ्याम् सोमावती शान्तवतीश्वराभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् पशुपालकाभ्याम् जगत्त्रयीरक्षणबद्धहृद्भ्याम् समस्तदेवासुरपूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम्